अथ श्री दामोदरस्तोत्रं मत्स्याकृतिधर जय देवेश वेदविबोधक कूर्मस्वरूप मन्दरगिरिधरसूकररूप भूमिविधारक जयदेवेश काञ्चनलोचन नरहरिरूप दुष्टहिरण्यकभञ्जन जय भो जय जय वामन दुष्टकुलान्तकभार्गवरूपा जय विश्रवससुतः विध्वंसिन् जय कंसारे यदुकुलतिलक जय वृन्दावनचर देवेश देवकीनन्दनन्दकुमारा जय गोवर्धन वत्सारे धेनुकभञ्जन जय कंसारे रुक्मिणिनायक जय गोविन्द सत्यावल्लभपाण्डवबन्धो भगवरवाहन जय पीठारे जय मुरभञ्जन पार्थसखे त्वं भौमविनाशक दुर्जनहारिं पालक जय देवेश शुभगणपूरित जय विश्वेश जय पुरुषोत्तम नित्य विबोधा भूमि परांतक का कारण रूप जय खरबंजन देव वरेण्य विधि भवमुखसुरसतसुवन्दितसच्चरणाम्बुज कुञ्जजनेत्रा सकलसुरासुरनिग्रहकारिन् भूतनिवारण जय देवेशा यद्भ्रूविभ्रममात्रा तदिदम् आकमलाशनशम्भुविपाद्यं सृष्टिस्थितिलय सर्वं शिरचरवल्लभस त्वं जय भो जय यमलार्जुनभञ्जनमूर्ते जय गोपी पाञ्चाली परिपालन जय भो जय गोपी जनरञ्जन जय भो जय सततसुकार्णव जय कञ्जाक्षा जय जननीकरपाशसुबद्ध हरणान्नवनीतस्य सुरेश बालक्रीडानपरजय भो त्वं मुनिवरवन्दितपादपद्मेश कालियापणिपणमर्दनजय भो द्विजपत्यर्पितमत्सि विभोन्नम् क्षीराम्बुदिकृतनिलयन देव वरद महाबल जय जय कान्त दुर्जन मोहन स्वरूप सज्जन बोधककल्किस्वरूप जय युगकृत् दुर्जन विध्वंसिन् जय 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 भो जय विश्वात्मन् जय युगकृत् दुर्जन विध्वंसिन् जय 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 भोजय विश्वात्मन् <laughs> इति मन्त्रं पठन्नेव कुर्यान्नीराजनं बुधः घटिकद्वयशिष्टायां स्नानं कुर्याद्यथाविधि अन्यथा नरकं याति यावदिद्रांश्चतुर्दश इति कार्तिकदामोदरस्तोत्रं सम्पूर्णम्